श्रीगुरुभ्यो नमः। श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते। भूषणसारः नामार्थनिर्णयः। नाम इत्युक्ते प्रातिपदिकं। नाम्नः अर्थः नामार्थः अथवा नाम्नः अर्थाः नामार्थाः। नामार्थानां निर्णयः। नाम्नः अयमेव अर्थः, इमावेव अर्थौ, इमे एव अर्थाः इत्येवं यः निर्णयः विचारपूर्वकं यः सिद्धान्तः क्रियते सः निर्णयः नामार्थनिर्णयः। नामार्थान् आह वदति, नामार्थान् वदति इत्युक्ते मूलग्रन्थः इति ज्ञायते। कारिका, वैयाकरणसिद्धान्तकारिका कथमस्ति? एकं द्विकं त्रिकं चाथ चतुष्कं पंचकं तथा नामार्थः इति सर्वेऽपि पक्षाः शास्त्रे निरूपिताः। नामार्थः एकं, नामार्थः द्विकं, नामार्थः त्रिकं, नामार्थः चतुष्कं अथवा नामार्थः पंचकं च। इति सर्वे अमी पक्षाः शास्त्रे निरूपिताः। एवञ्च पंचपक्षाः सन्ति, पंचपक्षाः सन्ति, पंच अर्थाः सन्ति। एक एव अर्थः इति एकः पक्षः, द्वावर्थौ इति द्वितीयः पक्षः, त्रयः अर्थाः इति तृतीयः पक्षः, चत्वारः अर्थाः इति चतुर्थः पक्षः, पंच अर्थाः इति पंचमः पक्षः। पक्षः इत्युक्तत्वात् तत्र तत्र अस्माकं शास्त्रे तत्र तत्र शास्त्रनिर्वहणार्थं सः पक्षः आश्रीयते। क्वचित् सूत्रकाराणाम् एकं प्रातिपदिकार्थः इति पक्षः इष्टः, क्वचित् सूत्रकाराणां द्विकं प्रातिपदिकार्थः इति पक्षः इष्टः। कथं ज्ञायते? सूत्रकाराणां सूत्रप्रणयनशैल्या ज्ञायते। यदि सूत्रम् एवम् अस्ति वा, ओ तर्हि एकं प्रातिपदिकार्थः इति पक्षम् आचार्येण पक्षः अवलम्बितः। एवमस्ति वा सूत्रशैली, तर्हि द्विकम् इति पक्षः आश्रितः। सूत्रकारग्रन्थो वा भवतु, सूत्रं वा भवतु, वार्तिकं वा भवतु, भाष्यं वा भवतु, सर्वत्र शास्त्रत्रयपर्यालोचनया एवं सिद्ध्यति। लोकव्यवहारः यथा कथञ्चित् भवतु, तत्र अस्माकं निर्बन्धः नास्ति। यतः एक एव इति न उक्तम्, एक एव सिद्धान्तः इति न उक्तं, पञ्चपक्षाः इति उक्तं। किमर्थम् इत्युक्ते अस्माकं शास्त्रे तेषां आचार्याणां व्यवहारनिर्वहणार्थम् एवं पञ्चपक्षाः। तत्र क्रमः एकम् इत्युक्ते यः कोऽपि एकः अर्थः इति न। द्विकम् इत्युक्ते तत्र यौ कावपि द्वौ अर्थौ इति न। पञ्च अर्थानां मध्ये यः कोऽपि एकस्मिन् पक्षे अन्तर्भवितुमर्हति। द्विकमिति पक्षे यौ कावपि अर्थौ तत्र अर्थत्वेन अन्तर्भवितुम् अर्हतः इति न। तत्र कश्चन क्रमः विद्यते। एकं कः क्रमः इत्युक्ते जातिः व्यक्तिः लिङ्गं संख्या कारकम् इति क्रमेण पंच अर्थाः। एकम् इति पक्षे जातिः अर्थः, द्विकम् इति पक्षे जातिः व्यक्तिश्च, त्रिकम् इति पक्षे जातिः व्यक्तिः लिङ्गं च, चतुष्कम् इति पक्षे जाति व्यक्ति लिङ्ग संख्याः, पंच अर्थाः इति पक्षे जाति व्यक्ति लिङ्ग संख्या कारकाणि इत्येवं रीत्या। एकं जातिः
तत्र जातिः इति उक्तं, तथापि अस्माभिः प्रवृत्तिनिमित्तम् इति स्वीकर्तव्यं। प्रवृत्ति शब्दस्य प्रवृत्तये शब्दः एकस्मिन् अर्थे वाचकत्वेन प्रवर्तते। यं कमपि अर्थं बोधयितुं तस्मिन् अर्थे शब्दः प्रवर्तते। तस्मिन् अर्थे प्रवृत्त्यर्थं शब्दस्य निमित्तानि अपेक्ष्यन्ते। यदि तस्मिन् अर्थे तत्तन्निमित्तं स्यात्, स्वस्वप्रवृत्तिनिमित्तं स्यात्, तदानीमेव सः शब्दः प्रवर्तते। एकः शिवमन्दिरं प्रति गच्छति, अन्यः तावत् विष्णुमन्दिरं प्रति गच्छति। किमर्थम् अयं तत्र प्रवर्तते, सः तावत् अत्र प्रवर्तते इत्युक्ते तस्य प्रवृत्तिनिमित्तं तत्र विद्यते। किमर्थम् अयं जनः तन्मन्दिरं प्रति नागच्छति, किमर्थम् अयं जनः एतन्मन्दिरं प्रति नागच्छति इत्युक्ते प्रवृत्तिनिमित्तं नास्ति। तद्वत् शब्दविषयेपि प्रवृत्तिनिमित्तम् अस्ति। प्रवृत्तिनिमित्तानि च चत्वारि सन्ति: जातिः, गुणः, क्रिया, यदृच्छा इति चत्वारि प्रवृत्तिनिमित्तानि। घटशब्दः कम्बुग्रीवादिमत् पदार्थे प्रवर्तते। किमर्थम् इत्युक्ते तत्र घटत्वम् इति निमित्तं विद्यते। घटशब्दप्रवृत्त्यर्थं घटत्वनिमित्तं विद्यते। घटत्वं च जातिः। अतः घटशब्दः जातिप्रवृत्तिनिमित्तकः। जातिः प्रवृत्तिनिमित्तं यस्य सः जातिप्रवृत्तिनिमित्तकः। शुक्लशब्दः शुक्लः पटः इत्यत्र शुक्लशब्दः तस्मिन् पटे प्रवर्तते। किमर्थम् इत्युक्ते तत्र एव शौक्ल्यं विद्यते। शौक्ल्यं नाम गुणः। पटे शुक्लः अस्ति इति प्रयोगः। पटे वस्त्रे शुक्लगुणः अस्ति। किमर्थं केशे शुक्लः अस्ति इति न तत्र युवविषये चिन्त्यताम्। केशे शुक्लः अस्ति, शुक्लः इत्युक्ते शुक्लगुणः। केशेषु शुक्लः अस्ति इति किमर्थं न प्रयुज्यते इत्युक्ते तत्र प्रवृत्तिनिमित्तं नास्ति। शौक्ल्यं नाम किं रूपम् इत्युक्ते गुणरूपम्। अतः शुक्लादिशब्दाः गुणप्रवृत्तिनिमित्तकाः। क्रिया, पाचकः इति शब्दः कस्मिंश्चित् प्रवर्तते, अन्यस्मिन् सः शब्दः न प्रवर्तते। किं कारणं? यस्मिन् प्रवर्तते तत्र एव पाकक्रिया विद्यते। क्रियाप्रवृत्तिनिमित्तकः शब्दः। यत्र जातिः अपि प्रवृत्तिनिमित्तं नास्ति। यतः जातिः किं रूपा इत्युक्ते नित्यम् एकम् अनेकानुगतं सामान्यम् इति तथा स्यात्। कश्चन पुरुषः विद्यते, सर्वेपि जनाः तं पुरुषं डित्थ इति वदन्ति। इदानीमपि पट्टपेरि इति उच्यते। किमर्थं डित्थः इति सः निर्दिश्यते? किं डित्थत्वम् इति काचन जातिः विद्यते? न, यतः सः एकः एव पुरुषः। यदा तावत् अनेकव्यक्तयः सन्ति तदानीमेव जातिः सिद्ध्यति। डित्थत्वं स्यात्, परन्तु डित्थत्वं जातिः न। आकाशत्वं न जातिः इति उच्यते किल। तत्र पश्यतु, आकाशत्वम् इति कश्चन विद्यते, परन्तु आकाशत्वं जातिः न। आकाशत्वं नास्ति इति न अङ्गीक्रियते। सम्यक् द्रष्टव्यं। तत्र आकाशत्वं विद्यते, परन्तु आकाशत्वं जातित्वेन न स्वीकर्तव्यम् इति तात्पर्यम्। अतः डित्थत्वं न जातिः, डित्थत्वं न गुणः, डित्थत्वं न क्रिया। तर्हि डित्थत्वं विद्यते इति कारणात् किल डित्थशब्दः तस्मिन् प्रवृत्तः। डित्थत्वं किं रूपं? न जातिरूपं, न वा गुणरूपं, न वा क्रियारूपं। तर्हि किं रूपम् इत्युक्ते यदृच्छारूपं। यदृच्छा इत्युक्ते वक्तुः इच्छा एव। वक्ता यः विद्यते, प्रप्रथमं यः तं पुरुषं प्रति डित्थः इति प्रयुक्तवान्, डित्थ इत्येवं शब्देन सः निर्देष्टव्यः इति तस्य काचन इच्छा जाता। तादृश इच्छा
इच्छा विषयः अस्ति डित्थत्वम् एवञ्च स एव विषयः यदृच्छा एव यदृच्छा इत्युक्ते वक्तुरिच्छा विषयत्वं वक्तुरिच्छा विषयः इति स्वीक्रियताम् तदेव डित्थत्वमेव विषयः अतः यदृच्छा प्रवृत्ति निमित्तकः विद्यते डित्थः डवित्थः इत्यादि शब्दाः एकं नामशब्देन प्रातिपदिकं गृह्यते सुबन्तस्थलेषु प्रकृतिः प्रातिपदिकम् इति उच्यते प्रकृतिः एव नाम तद्भिन्नतया प्रत्ययः विद्यते सः सुप् इदानीं पूर्वत्र विद्यमानस्य प्रकृतिभागस्य प्रातिपदिकस्य नाम्नः एव अर्थः विचार्यते सुबर्थः न विचार्यते प्रातिपदिकस्य एकः एव अर्थः इति पक्षे जातिः इति उक्तं परन्तु अस्माभिः प्रवृत्तिनिमित्तम् इति स्वीकर्तव्यं जातिः इति प्रवृत्तिनिमित्तं यतः जातिः इत्युक्ते चतुर्विधप्रवृत्तिनिमित्तेषु जातिः अन्यतमा सत्यम् अतः जातिः इत्युक्ते गुणः इत्यादयः यतः एकं प्रातिपदिकार्थः इति पक्षे शुक्लः इत्यपि प्रयोगः इष्टः किल शुक्लः पाचकः डित्थः एकं अथवा तेषां शब्दानाम् एकं प्रातिपदिकार्थः इति पक्षे तेषां शब्दानां सिद्धिः न भवति अतः एकं नाम जातिः इति यद्यपि ग्रन्थकारैः उक्तं तथापि उपलक्षणत्वेन अङ्गीकृत्य प्रवृत्तिनिमित्तमेव प्रातिपदिकस्य अर्थः किं कारणं लाघवेन तस्याः एव वाच्यत्व औचित्यात् किमर्थम् एकः इति पक्षे जातिः इत्येव अहं वदामि परन्तु स्वीकारवेलायां प्रवृत्तिनिमित्तम् इति स्वीकरोतु किमर्थं जातिः एव अङ्गीक्रियते इत्युक्ते लाघवमेव कारणं किमर्थं व्यक्तिः स्वीक्रियताम् एकं प्रातिपदिकार्थः इति व्यक्तिः एव एकं प्रातिपदिकार्थः इति लिङ्गमेव एकं प्रातिपदिकार्थः इति क्रिया एव इत्येव कारकमेव इत्येवं स्वीकर्तुं शक्यते किल इति चेत् न लाघवम् अस्ति किं लाघवं जातिः तावत् अनेकव्यक्तिषु विद्यते अतः यदि प्रातिपदिकस्य जातिः अर्थः इति स्वीक्रियते तर्हि एतादृश प्रातिपदिकवाच्यजात्यवच्छिन्नत्वेन सर्वासामपि व्यक्तीनां ग्रहणं स्यात् लघुना उपायेन ग्रहणं स्यात् यतः इयं जातिः सर्वत्र व्यापृता विद्यते यद्यपि व्यक्तयः अनेकाः सन्ति परन्तु तासु सर्वास्वपि व्यक्तिषु जातिः प्रसृता विद्यते अतः यदि इयं जातिः वाच्या इति अङ्गीक्रियते तर्हि एतादृशजातिसम्बद्धत्वात् हेतोः सर्वासामपि व्यक्तीनां ग्रहणं सुशकम् इति कारणात् लाघवं विद्यते अतः एकं प्रातिपदिकार्थः इति पक्षे जातिः लाघवेन तस्याः एव वाच्यत्व औचित्यात् लाघव उपायः विद्यते इति कारणात् जातिः एव एकः प्रातिपदिकार्थः इति पक्षे जातिः एव प्रातिपदिकार्थः इति स्वीकरणम् उचितम् वाच्यत्वं शब्दवाच्या जातिः इति अनेकव्यक्तीनां वाच्यत्वे गौरवात् व्यक्तिः पक्षे प्रातिपदिकस्य व्यक्तिरेव अर्थः इति पक्षे व्यक्तयः अनेकाः सन्ति एवञ्च शब्दस्य अनेकव्यक्तिषु शक्तिः विद्यते इत्युक्ते गौरवं भवति किं कारणं किं गौरवं कीदृशं गौरवम् इत्युक्ते व्यक्तीनाम् अनन्त्यं विद्यते अनन्ताः व्यक्तयः किम् अस्मिन् लोके शतमेव घटाः सन्ति इति वक्तुं शक्यते सहस्रं कोटिः लक्षं नैव संख्या एव परिमिता नास्ति अतः अपरिमिताः व्यक्तयः प्रातिपदिकस्य अर्थाः इत्युक्ते तद् गौरवं भवति तदपेक्षया एतत् लाघवम् इति व्यक्तिः
प्रातिपदिकवाच्यः व्यक्तिः प्रातिपदिकवाच्या इति पक्षे गौरवं, जातिः प्रातिपदिकवाच्या इति पक्षे लाघवम्। समाप्तं। वक्तव्यः विषयः प्रस्तुतः इदानीम् उक्तः। तदनन्तरं न च व्यक्तीनामपि प्रत्येकम् एकत्वात् विनिगमनाविरहः। एवं हि एकस्यामेव व्यक्तौ शक्त्यभ्युपगमे व्यक्त्यन्तरे लक्षणायां स्वसमवेताश्रयत्वं संसर्गः इति गौरवं, जात्या तु सहाश्रयत्वमेव संसर्गः इति लाघवम्। अन्यः वक्तुम् आरब्धवान् किमिति, व्यक्तिपक्षेपि लाघवं विद्यते। कथं लाघवं? तत्र व्यक्तिः इति यदा अनेकाः व्यक्तयः आद्रियन्ते तदानीमेव किल गौरवं। पुरतः या व्यक्तिः अस्ति, या व्यक्तिः समुपस्थिता विद्यते, सा एका एव व्यक्तिः प्रातिपदिकस्य वाच्या, प्रातिपदिकवाच्या इति अङ्गीक्रियताम्। शक्तिग्रहसमये, शक्तिग्रहः नाम तत्र प्रयोज्यप्रयोजकवृद्धयोः व्यवहारः। व्यवहारं पश्यति कश्चन शिशुः, तदानीम् एकामेव व्यक्तिम् आदाय शक्तिग्रहः तस्य भवति। कथं? प्रयोजकः गामानय इति वदति, तदा एका एव गोव्यक्तिः अस्ति। गां बधान, प्रयोज्यः श्रुत्वा गाम् आनयति, एका एव गौः आनीयते। तर्हि सः यद्यपि तदनन्तरं गोशब्दस्य न केवलम् अस्यां गविशक्तिः, गोप्रातिपदिकं न केवलम् इमां गां प्रतिपादयति, अपि तु सर्वाः अपि गाः गोप्रातिपदिकं प्रतिपादयितुं शक्नोति इति तदनन्तरं यद्यपि अयं निश्चिनुते, तथापि शक्तिग्रहसमये एकामेव व्यक्तिम् आदाय तस्याः व्यक्तेः गो इति प्रातिपदिकस्य च मध्ये सम्बन्धः विद्यते इति अयं गृह्णाति। तर्हि अत्रापि लाघवमेव। शक्तिग्रहसमये एका एव व्यक्तिः स्वीक्रियते, अनेकाः व्यक्तयः न स्वीक्रियन्ते इति लाघवमेव। न च व्यक्तीनामपि प्रत्येकम् एकत्वात्, प्रत्येकं व्यक्तिः यदि स्वीक्रियते तदानीम् एका एव व्यक्तिः। तर्हि लाघव उपायः उभयत्र विद्यते। जातिः अपि एका, व्यक्तिः अपि एका। जातिग्रहणेपि लाघवं, व्यक्तिग्रहणेपि लाघवमेव। एवञ्च उभयोर्मध्ये विनिगमनाविरहः, उभयोर्मध्ये अन्यतर साधकप्रमाण अभावः। अन्यतर अर्थः इत्युक्ते जातिरूपः अर्थः एव ग्राह्यः, व्यक्तिरूपः अर्थः एव ग्राह्यः इति अन्यतर पदार्थग्रहणसाधकप्रमाणं नास्ति। तदेव विनिगमनाविरहः इति उच्यते। विनिगमनाविरहः इति चेत् न च, एवं न वक्तव्यं। व्यक्तीनामपि प्रत्येकम् एकत्वात् विनिगमनाविरहः इति चेत् न। किं कारणम्? एवं हि एकस्यामेव व्यक्तौ शक्त्यभ्युपगमे तदुक्तरीत्या अहम् अङ्गीकृत्य अहं प्रतिपादयामि। इदानीं प्रथमदिने शुक्ला काचन गौः आनीता। प्रयोजकवृद्धः गाम् आनय इति वदति, प्रयोज्यः वृद्धः शुक्लां गाम् आनयति। तर्हि तदुक्तरीत्या गोप्रातिपदिकस्य तस्याः शुक्लगोः च मध्ये सम्बन्धः गृहीतः। परन्तु द्वितीयदिने अस्माकं व्यवहारः, अनुभवः कथं विद्यते इत्युक्ते, द्वितीयदिने अन्यस्मिन् स्थले कृष्णवर्णगां दृष्ट्वा अयं शिशुः गौः इति वदति वा न वा, वक्तुं शक्नोति वा न वा? वक्तुं शक्नोति। तर्हि एतत् कथं सिद्ध्यति? यतः पूर्वस्मिन् दिने या व्यक्तिः सा अन्या, द्वितीयदिने या व्यक्तिः सा अन्या। तर्हि इदानीं व्यवहारः विद्यते। यां गाम् आदाय
शक्तिग्रहः गो प्रातिपदिकस्य तस्याः गोः च मध्ये विद्यमानसम्बन्धः शक्तिः गृहीता न केवलं तेन शब्देन सा एव गौः स्वीक्रियते तेन शिशुना सः शिशुः द्वितीयदिने अन्यां गां दृष्ट्वापि तस्याः गोः अपि प्रतिपादने गो शब्दः शक्तः इति निश्चित्य तां गां दृष्ट्वा गौः इति स्वयं प्रयुङ्क्ते अथवा यदि अन्यः कश्चन गौः कः गौः का इति पृच्छति तर्हि अन्यां कृष्णवर्णां गां प्रदर्श्य इयमेव इति निर्दिशति। तदुक्तरीत्या यदि या व्यक्तिः उपस्थिता या एकत्वविशिष्टा व्यक्तिः उपस्थिता सा एव गृह्यताम्। यदि सा गृह्यते तर्हि अनेकव्यक्तिप्रसङ्गः नास्ति। तर्हि जातिः यथा वा एका तद्वत् अस्मिन् सन्दर्भे व्यक्तिरपि एका एव किल इति उक्तं किल। तर्हि द्वितीयदिने अन्या काचन गौः गोशब्देन निर्देष्टुं न शक्या परन्तु गोशब्देन निर्दिश्यते। तर्हि त्वया किं वक्तव्यं? प्रथमदिने गोशब्दस्य शुक्लगोः च मध्ये यः सम्बन्धः गृहीतः तादृशशुक्लगवि यत् गोत्वं विद्यते तादृशगोत्वजात्यवच्छिन्ना एव द्वितीयदिने दृश्यमाना कृष्णा गौः इति स्वीकृत्य तदनन्तरं शक्तिग्रहवेलायां यस्य शब्दस्य यस्याः व्यक्तेश्च मध्ये सम्बन्धः गृहीतः सः शब्दः न केवलं तां व्यक्तिं निर्दिशति प्रतिपादयति अपितु तद्व्यक्त्यवच्छेदक जात्यवच्छिन्न व्यक्त्यन्तरमपि प्रतिपादयितुं गोशब्दः शक्नोति इत्येवं वक्तव्यं। तर्हि तत्र क्लेशः विद्यते किल। कः क्लेशः? वस्तुतः यस्य शब्दस्य येन पदार्थेन सह सम्बन्धः गृहीतः सः शब्दः न केवलं तं पदार्थम् अथवा तां व्यक्तिं निर्दिशति अपितु व्यक्त्यन्तरमपि निर्दिशति एवं रीत्या इति क्लेशः विद्यते। एवं च एकः प्रातिपदिकार्थः एकं प्रातिपदिकार्थः इति पक्षे जातिग्रहणे एव जातिः एव सः अर्थः इति ग्रहणं लाघवं भवति। व्यक्तिः सः अर्थः इति ग्रहणं तावत् गौरवमेव। एवं हि एकस्यामेव व्यक्तौ शक्त्यभ्युपगमः यदि स्वीक्रियते तर्हि व्यक्त्यन्तरे लक्षणायां व्यक्त्यन्तरे सः शब्दः कः? गोशब्दः प्रप्रथमं शक्तिग्रहवेलायां यः पदार्थः तत्र सन्निहितः तस्मिन्नेव पदार्थे तस्य शब्दस्य शक्तिः विद्यते। तद्भिन्न गवां निर्देशविषये तावत् सः शब्दः लक्षकः एव। लक्षणया एव इतरगाः सः शब्दः निर्दिशति इति स्वीकर्तव्यं किल। यतः शक्तिः कुत्र गृहीतः? व्यक्तौ एव व्यक्तिविशेषे गृहीतः। तर्हि इतरव्यक्त्यन्तरे तावत् लक्षणा स्वीकर्तव्या किल। लक्षणा तावत् कथं? शक्यसम्बन्धो लक्षणा इत्युक्ते शक्यः गोशब्दस्य शक्यः तावत् तस्मिन् दिने नापि सर्वाः अपि शुक्लाः गावः अपितु तस्मिन् दिने या शुक्ला गौः सन्निहिता तस्यामेव तस्य शब्दस्य शक्तिः इति स्वीकर्तव्यम्। तत्र गोत्वं विद्यते। तादृश गोत्वेन सम्बद्धः विद्यते इतरा गौः। शक्यसम्बन्धः एवं प्रकारेण विद्यते इति कारणात् लक्षणया एव गोशब्दः व्यक्त्यन्तराणां प्रतिपादकः स्यात् एवं स्वीकर्तव्यम्। अतिगौरवं किल इति वदति। सत्यं सत्यं
प्रतिव्यक्त्यन्तर निर्देश समये पृथक् पृथक् लक्षणा अङ्गीकर्तव्या। एवं हि एकस्यामेव व्यक्तौ शक्त्यभ्युपगमे व्यक्त्यन्तरे लक्षणायाम् इत्युक्ते व्यक्त्यन्तरे लक्षणा स्वीकर्तव्या एव। स्वसमवेताश्रयत्वं संसर्गः स्व इति तस्मिन् दिने या शुक्ला गौः सा एव स्वशब्देन गृह्यते। तादृश गो समवेता विद्यते गोत्वजातिः। तादृश समवेतायाः गोत्वजातेः आश्रयः विद्यते अन्या गौः। अयमेव संसर्गः सम्बन्धः कयोः? तस्मिन् दिने या गौः दृष्टा तस्याः गोः द्वितीयदिने या गौः दृश्यते तस्याः गोः च मध्ये कीदृशसम्बन्धः इत्युक्ते स्वसमवेत आश्रयत्वं सम्बद्धः। स्व तद्दिन शुक्लगो समवेत समवायसम्बन्धेन यत् गोत्वं विद्यते तादृशगोत्वस्य आश्रयः विद्यते इयं गौः द्वितीयदिने विद्यमानम्। एवञ्च आश्रयत्वमेव संसर्गः इति गौरवं। जात्या तु सहाश्रयत्वमेव संसर्गः इति लाघवं। जातिः इति पक्षे कः? सहाश्रयत्वमेव। पश्यतु, प्रथमदिने गो प्रातिपदिकस्य शुक्लगोनिष्ठ गोत्वस्य च मध्ये सम्बन्धः गृहीतः। अवगतं वा? शुक्लगो व्यक्तौ सम्बन्धः न, शुक्लगो व्यक्तिनिष्ठ गोत्वजातौ गोत्वजात्या सह गोशब्दस्य सम्बन्धः इति गृहीतः। तादृशजात्याश्रयत्वं सर्वस्यापि विद्यते। तादृशजात्याश्रयः प्रथमदिने आगता गौः अपि तादृशजात्याश्रयः, द्वितीयदिने समागता गौः अपि तादृशजात्याश्रयः एव। तर्हि सहाश्रयत्वमेव संसर्गः। जात्या तु सहाश्रयत्वमेव संसर्गः इति लाघवं। यावत्पर्यन्तं मध्ये उभयोर्मध्ये अनेके पदार्थाः आगच्छन्ति तावत्पर्यन्तं गौरवम्। उभयोर्मध्ये இல்லையா, ரெண்டு பேருக்கு நடுவில் மீடியேட்டர் நிறைய வந்ததுன்னா கஷ்டம் தானே என்றைக்குமே. டைரெக்டாக நம்ம பேசுகிறதுக்கும் மீடியேட்டர் மூலமாக பேசுகிறதுக்கும் அவ்வளோ வித்தியாசம் இருக்குது. சில சமயத்துக்கு மீடியேட்டர் தேவை தான், ஆனால் மீடியேட்டரே ரொம்ப பிரச்சனை பண்ண ஆரம்பிச்சிட்டான்னா ஒரு மீடியேட்டர் பரவாயில்ல. அது மாதிரி நிறைய மீடியேட்டர், சப்தத்துக்கும் வியக்திக்கும், அந்த வியக்திக்கும் ஜாதிக்கும், அந்த ஜாதிக்கும் ரெண்டாவது நாள் இருக்கக்கூடிய கோவுக்கும். அப்போ எந்த சப்தத்துக்கும் எந்த சப்தத்துக்கும் எந்த அர்த்தத்துக்கும் சம்பந்தமோ அதோட மட்டும் இல்லை, நடுவில் மறுபடியும் ஒரு ஜாதி, தாதிருஷ ஜாதி ஆசிரயத்துவம்னு ஒரு சம்சர்க்கம். இப்போ அப்படி இல்லையே, ஜாத்தியில் தான்னா ஏதாதிருஷ ஜாத்தி ஆசிரயத்துவம் எல்லா கோவுக்கும் இருக்குன்னு சொல்லிடலாம் இல்லையா. जात्या तु सहाश्रयत्वमेव संसर्गः इति लाघवं। किंच एवं विशिष्टवाच्यत्वम् अपेक्ष्य नागृहीत विशेषणन्यायात् जातिरेव वाच्या इति युक्तं। व्यक्तिबोधस्तु लक्षणया। विशिष्टवाच्यत्वम् अपेक्ष्य एवं विशिष्टवाच्यत्वम् ஒன்று வேணா பண்ணலாமே. அடுத்த பட்சம் गो शब्दस्य गोत्व विशिष्ट गवि शक्ति. இது நேற்று ஏதோ பிரசங்காத் பார்த்தோம் மறந்து போச்சு எனக்கு. ஜாதி விசிஷ்ட வியக்தியில சக்தி, கேவல ஜாத்தின்னு வச்சுக்க வேணாம். எப்படி கேவல ஜாதி வேண்டாம், ஜாதி விசிஷ்ட வியக்தௌ கோ சப்தஸ்ய சக்தி அப்படி வச்சுக்கலாமே. இப்போ ஒன்றும் சப்தம் ப்ராப்ளமே இல்லையா. गोत्व जाति विशिष्ट गो व्यक्तौ प्रथम दिन सन्निहित गो व्यक्तौ शक्ति वच्चुकोंग. अब गो शब्दस्य प्रथम दिन सन्निहित गवि एव शक्ति परंतु सा गो व्यक्ति कथं विद्यते इत्युक्ते गोत्वावच्छिन्ना विद्यते. विशिष्टवाच्यत्वम् एतत् किमुच्यते? विशिष्टवाच्यत्वं. विशिष्ट इति जाति विशिष्टा व्यक्तिः एव वाच्या. जाति विशिष्टा व्यक्तिः, जाति विशिष्ट व्यक्तौ
वाच्यत्वं विद्यते, विशिष्टवाच्यत्वं। तर्हि विशिष्टवाच्यत्वपक्षे व्यक्तिः एव एकः प्रातिपदिकार्थः इत्युक्ते व्यक्तिः एव इति स्वीकर्तुं शक्यते किल इति सः पृच्छति। तदानीं वदति न न, तदपेक्षया अपि केवलं जातिः एव वाच्या इति अङ्गीकारः एव सुलभः विद्यते। किं कारणं पश्यतु, इदानीं गोशब्दस्य केवल गोव्यक्तौ शक्तिः नाङ्गीक्रियते त्वया, गोत्वविशिष्ट गोव्यक्तौ शक्तिः अङ्गीकार्या, तर्हि गोव्यक्तिः विशिष्टा विद्यते। विशिष्टस्य ज्ञानं विशेषणज्ञानं विना सम्भवति वा? नागृहीत विशेषणा बुद्धिः, बुद्धिः अस्माकं बुद्धिः अगृहीत विशेषणा, यावत्पर्यन्तं विशेषणं न गृह्णाति तावत्पर्यन्तं विशिष्टमपि ग्रहीतुं न शक्नोति। पटः शुक्लः इति मम बुद्धिः गृह्णाति इति स्वीक्रियतां। पटः शुक्लः, तत्र विशेष्यं विद्यते पटः, विशेषणं विद्यते शुक्लगुणः अथवा शौक्ल्यं। शुक्लः इत्यपि वक्तुं शक्यते, शौक्ल्यम् इत्यपि वक्तुं शक्यते। तत्र शुक्लः पटः इत्यत्र शुक्लशब्दः गुणिपरतया प्रयुज्यते। शुक्लः पटः इत्यत्र शुक्लशब्दः गुणिपरतया न तु गुणपरतया। शुक्लः इति कदा मया वक्तुं शक्यते इत्युक्ते, वक्तुं वा बोद्धुं वा कदा अहं शक्नोमि इत्युक्ते, शौक्ल्यं नाम किं तत्र विशेषणं शुक्लः पटः इत्यत्र शुक्लः पटः विशेष्यं विद्यते, शौक्ल्यं विशेषणं विद्यते। यदि अहं किं नाम शौक्ल्यम् इति न जानामि तर्हि पटं दृष्ट्वा शुक्लः इति निर्देष्टुं वा बोद्धुं वा नैव प्रभवामि। एवञ्च अगृहीतविशेषणा बुद्धिः विशेषणं विशेष्यं न गृह्णाति इति न्यायात् यदि कश्चन पदार्थः विशिष्टत्वेन ग्राह्यः तर्हि विशेषणज्ञानम् आवश्यकमिति कारणात् प्रकृते विशिष्टे शक्तिः इति त्वया उक्तं किल, तत्रापि विशिष्टस्य विशिष्टत्वेन ग्रहणार्थं विशेषणज्ञानम् आवश्यकमिति कारणात् गो प्रातिपदिकस्य विशेषणभूते विशेषणीभूते जातौ एव शक्तिः इति स्वीकर्तव्यं, तदेव लाघवम्। अवगतं वा? किञ्च एवं विशिष्टवाच्यत्वम् अपेक्ष्य नागृहीतविशेषणन्यायात् जातिरेव वाच्या इति युक्तं। एवञ्च द्वाभ्याम् अथवा त्रिभिः प्रकारैः अस्मिन् पक्षे व्यक्तिः एकः इति एकशब्देन व्यक्तिः ग्रहीतुं शक्यते इति पक्षः त्रिभिः प्रकारैः निराकृतः। तर्हि व्यक्तिबोधः कथं भवति इति चेत् लक्षणया एव भवति। कथं? घट अस्मिन् पक्षे एकः प्रातिपदिकार्थः इति पक्षे एकशब्दस्य जातिः एव अर्थः इति उक्तं। तर्हि घटे जलमानय इति वदति, तत्र घटप्रातिपदिकं प्रयुक्तं। घटप्रातिपदिकस्य घटत्वजातौ एव शक्तिः विद्यते। तर्हि कथं वा घटत्वजातौ अयं तावत् घटमेव आनयति, न तु घटत्वजातिम् आनयति। कथं वा घटप्रातिपदिकेन घटजातिः घटव्यक्तिः गृहीता इत्युक्ते सः लक्षणया गृह्णाति। प्रयोक्ता किं वदति? घट अस्मिन् पक्षे घटम् आनय अथवा घटे जलमानय इत्यत्र प्रयोक्ता तावत् घटपदं घटत्वपरतया एव प्रयुङ्क्ते, तत्र एव शक्तिः विद्यते। परन्तु घटत्वजाति आनयनं दुष्करम् अथवा घटत्वजातौ जलानयनं न शक्यम् इति कारणात्, अनुपपत्तिः बीजं विद्यते इति कारणात् तादृश जाति विशिष्टव्यक्तिः एव गृह्यते। तर्हि शब्दः लक्षणया एव व्यक्तिं बोधयति। एवञ्च व्यक्तिबोधः बोद्धुः लक्षणया भवति इति अङ्गीकर्तव्यम्। एवञ्च तत्र विभक्त्यर्थान्वयोऽपि उपपद्यते इति दिक्। एवञ्च
लक्षणया इदानीं पश्यतु ह्यः गङ्गायां घोषः इत्यत्र गङ्गा इति प्रातिपदिकं ङी इति प्रत्ययः गङ्गा इति प्रातिपदिकस्य गङ्गा तीरे लक्षणा गङ्गा इति प्रातिपदिकं लक्षणा इति व्यापारेण गङ्गातीरं बोधयति तर्हि प्रत्ययः विद्यते ङी प्रत्ययस्य कः अर्थः इत्युक्ते अधिकरणत्वमर्थः किं प्रकृते गङ्गा अधिकरणं भवति अथवा गङ्गातीरम् अधिकरणं भवति इत्युक्ते लक्षणया यः पदार्थः बोधितः तत्र एव प्रत्ययार्थः अन्वेति तर्हि गङ्गातीरमेव अधिकरणं भवति तद्वत् प्रकृतेपि घटमानय इत्यत्र घटपदस्य यद्यपि घटत्वजातौ शक्तिः तथापि घट प्रातिपदिकं लक्षणया घटव्यक्तिं बोधयति इति कारणात् अम् इति सुप्रत्ययस्य अर्थः कर्मत्वं तत् कुत्र अन्वेति घटव्यक्तौ अन्वेति सर्वम् एवं रीत्या अत्र विवरणं द्रष्टव्यम् एवं च तत्र विभक्त्यर्थान्वयः अपि उपपद्यते इति दिक् एतादृशरीत्या एकं प्रातिपदिकार्थः एकः इति कः ग्राह्यः जातिः एव जातिरूपः अर्थः एव ग्राह्यः न तु व्यक्तिरूपः अर्थः इति निरूपितं श्रीगुरुभ्यो नमः।